ओम् नमो भगवते वासुदेवाय ॐ श्रीकृष्ण परमात्मने नमः सुरल्परानन्दरसात्मनेन त्वया समासादिदभोगलीला असीममानन्दभरं प्रपन्न महान्तमादमम्बुजाक्ष निरीयदे सौमयिमय माय रमापदिं विश्वमनोभिराम इति स्म सौवा कलिदाभिमाना निरीक्ष्य गोविन्द निरोहितो भू राधाभिधं पावदजालगौ मुरारे, अतिप्रियाङ्गोपवधुमुरारे भवानुबादाय विदूरम् तया सह स्वैरविहारकारी तिरोहिदेध त्वयुजादताप समं समेधा कमलाय दाक्ष वने वने त्वं परिमार्गयन्द्यो विषादमापुर्भगवन्वारम् हा चूदहा चम्बकर्निकारिगे मालति बालवल्य किं वीक्षितो नो हृदयैकचोरा इत्यादि तात्वल्प्रवणाभिलेवु निरीक्षितोऽयं सखि पङ्कजाक्ष पुरोममेत्याकुलमालबन्दी त्वाम् भावना चक्षुषि वीक्षकाजि दिगणी सखीनान्दिगिणीचकार यमुना तडान्दे तवानुचक्रु किल चेष्टिदानि विजित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां यदृशुच्छराधाम् तदः समन्दा विपिने समन्दा तमोवतारावधि मार्गयन्द्या यमुना तडान्दे कृशं विले भुच्छ जगुर्गुणस्ते तथा व्यथा सङ्कुलमानसानाम् प्रजाङ्गनाम् करुणैकसिन्धो जगत्त्रयै मोहनमोहनात्मा त्वम्प्रादुरासीरयै मन्दहासी सन्धिक्तसन्दर्शनमात्मकान्तम् त्वाम् वीक्षदन्यः सहसा तदानीं किं किं न चक्रु प्रमदादिभारान्